नमः सदसे नमः सदसस्तवये नमः सखीनां पुरोगाणां चक्षुषे नमो दिवे सप्रथसभां मे गोपाय एतसभ्याः सभासदः तानिन्द्रियावतः कुरु सर्वमायुरुपासतां सर्वेभ्यः श्रीवैष्णवेभ्यो महाभागवतेभ्यो नमः। अशेषेः परिषत् भवत्पादमूले मया समर्पिताम् इमां सवर्णीं दक्षिणां यत्किञ्चिदपि यथोक्तदक्षिणामिव स्वीकृत्य अत्रोपविष्टानाम् एतेषां भगवद्भागवत आचार्याणां सन्निधौ विज्ञापनं मया क्रियते। क्रियमाणं विज्ञापनम् अवधानेन श्रूयताम्। अस्य श्रीभगवतो देवदेवोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य देवदेवस्य जगत्कुटुम्बिनः जगद्रक्षणार्थमवतीर्णस्य श्रीलक्ष्मीनारायणस्वामिनः एवं श्रीगोदारङ्गनाथस्वामिनः कृपया श्रीमद्वेदमार्गप्रतिष्ठापनाचार्याणाम् उभयवेदान्तप्रवर्तकाचार्याणां श्रीमत्परमहंसपरिव्राजकाचार्याणां श्री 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 त्रिदण्डितन श्रीमन्नारायण रामानुजदेवस्वामी श्रीचरणानां मङ्गलाशासनपूर्वकं लोककल्याणार्थं राजराष्ट्राभिवृद्ध्यर्थं क्षेत्राभिवृद्ध्यर्थं सर्वसम्पत्समुद्ध्यर्थं समस्तमङ्गलावाप्त्यर्थं सङ्कल्पितनवाह्निक एककुण्डात्मक श्री सीतालक्ष्मणहनुमत्समेत श्रीरामचन्द्रस्वामिनः शताब्द्योत्सवप्रयुक्त महासाम्राज्यपट्टाभिषेकयुत वसन्तनवरात्रि महोत्सवक्रमणद्य श्रीरामनवदिवसे संकल्पित श्री सीताराम कल्याण महोत्सवाख्यकर्मण तन्मध्ये तत्तत्क्रियाकलापाः निर्विघ्नाः निरवच्छिन्नाश्च भूयासुरिच भवन्तो महान्तो न गृह्णन्तु। मम च एतत् कर्म कर्तुं योग्यता सिद्धिरस्ति न गृह्णन्तु भवन्तः इति तैरनुगृहीतः श्वासने उपविश्य ओं मम आत्मे वर्चावहवे स्वस्तवयन्वेन्धानास्तनवं कुशेम मह्यन्नमन्तां प्रतिशश्चतस्तया भिक्षेण प्रदनादेम मरुतो विष्णुरग्निः ममान्तरिक्षमृगोपमस्तु मह्यं वातः पवतां कामे अस्मिन् मयि देवार्धविनायन्तां मयि जाशीरस्तु मयि देवहूरिः देव्याहोतारावणिसन्तपूर्वेरिष्टास्यामतनुवासवीराः मह्यं निदन्तु मम यानि हव्यागोजः सत्यावनसो मे अस्तु ये नामानिगाङ्गतवच्चनाहं विश्वे देवासो अधिवोचरामे देवीश्वरदेवीधरणः कृणोति विश्वे देवासहविध्वं माहास्महे प्रदयामातनो धर्मानधामद्विषदे सोमनादन् अग्निर्मण्यं प्रतिनिधन् पुरस्तादो गोपाः परिबाहिणस्व प्रत्यञ्चो यन्त्र निगतः पुनस्ते वैशाहान् चित्तं प्रमुदा धाताधातुनां भुवनस्य यस्मदर्देवगोसुकार शाहो इमै यज्ञमश्विनो बृहस्पतिर्देवाः पहान् चिरमानन्यर्थात् उलब्धदानो महेशः सर्वयोसदस्मिन् हवे पुरुषोदः पुरुक्ष सनः प्रजायै हरेश्वरेन्द्रमानो वीरिशोमापराधाः येन सपत्नः पदे फलन्द्विन्द्राग्निभ्यारोबाधामहेतान् असवो रुद्रादित्यापरिस्थितं मोक्तं चेत्तारमधिनारुक्तन् अर्वाञ्चमिन्द्रमुदो हवामहे योगो युद्धनयश्वरिद्यः इवन्नो यज्ञं विहवेर्यस्वास्य कर्मो हरिवो वेदिनन्त्वा देवास्तां विश्वलोभाः पतयो वदन्ते तानो मन्त्रेशमोर्चन्द्रहानाशेनवागस्मानुपरिस्तुतेषु अयं मुहूर्तस्य मुहूर्तोऽस्तु पूर्वोर्वन्दिराश्रमेधिनं पाञ्चरात्रप्रवक्तारं वन्दे नारायणं प्रभं विश्वसेनं दधादालक्ष्यं भरद्वाजं कविन्दलं प्रतिष्ठादिमुनीन् वन्दे पाञ्चरात्रप्रवर्तकान् शुक्लापरधरं विष्णुदेववर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वसिद्धोपदेशे यस्य गुरुवक्त्राद्याः पारिषद्याः परश्वरं विघ्नं निघ्नं च तदं विश्वक्सेनं तमाश्रये तदेव लग्नं सुजं तदेव दानाबलं चन्द्रबलं तदेव विद्याबलं दैव यत्र योगेश्वरः कृष्णो यत्र पार्थोदनुद्भरः तत्र श्रीर्योभोधुर्भवाने धर्मधर्मः स्फुरे सकलकल्याणसाधनं नित्यजायते पुरुषस्तमयं नित्यं व्रजामि शरणं पूर्वादाद्येभ्यो नमः सर्वेभ्यो श्रीवैष्णवेभ्यो महाभागवतेभ्यो नमः नमस्कारं गृहात् दर्भे स्वासेनोदत्तान् धारयमानः पवित्र
त्रवाणिः प्राणानायम्य ओम पृथिव्याः मेघस्पृष्टरजिः कूर्मो देवता सुतुलं छन्दः आसनैव निरोगः अनन्तासनाय नमः प्रणवस्य परब्रह्मजिः परमहात्मा देवता देवे गायत्री छन्दः प्राणायामेव निरोगः कौन 11 मिनट बैकअप का नहीं ओम अपवित्रः पवित्रो वा सर्वावस्थांगतोऽपि वा विस्मरेत् पुण्डरीकाक्षं सबाह्याभ्यन्तरशुचिः पुण्डरीकाक्ष पुण्डरीकाक्ष पुण्डरीकाक्षाय नमः आचम्य ओम अच्युताय नमः ओम अनन्ताय नमः ओम गोविन्दाय नमः ओम केशवाय नमः ओम नारायणाय नमः ओम माधवाय नमः ओम गोविन्दाय नमः ओम विष्णवे नमः ओम मधुसूदनाय नमः ओम त्रिविक्रमाय नमः ओम वामनाय नमः ओम श्रीधराय नमः ओम ऋषिकेशाय नमः ओम पद्मनाभाय नमः ओम दामोदराय नमः ओम शुभाभ्युदयार्थं च शुभे शोभने मंगले मुहूर्ते अत्र पृथिव्यां जम्बूद्वीपे भरतवर्षे भरतखण्डे शताब्दे मेरो दक्षिणदिग्भागे श्रीरङ्गस्य उत्तरदिक्प्रदेशे श्रीकृष्णा गोदावरयोर्मध्यदेशे कल्याणमण्डपे समस्तदेवता भगवद्भागवताचार्य सन्निधौ अस्मिन् वर्तमान व्यावहारिकचान्द्रमानेन श्रीप्रभवादि षष्टिसंवत्सराणां मध्ये श्रीजयनाम संवत्सरे उत्तरायणे वसन्तऋतौ चैत्रमासे शुक्लपक्षे द्विनवम्यां शुभतिथौ वासरः जयवासरे शुभवासरे पुनर्वसु नक्षत्रे शुभयोग शुभकरण एवं गुण विशेषण विशिष्टायाम् अस्यां शुभतिथौ अस्य श्री भगवतो देवदेवोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्ड नायकस्य देवदेवस्य जगद्गुरुमिनः जगद्रक्षणार्थमवतीर्णस्य श्री लक्ष्मीनारायण स्वामिनः कृपया श्रीमद्वेदमार्ग प्रतिष्ठापनाचार्य उभय वेदांत प्रवर्तकाचार्याणां श्रीमत्परमहंस परिव्राजकाचार्याणां श्री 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 त्रिदण्डजन श्रीमन्नारायण रामानुजजीर स्वामी श्रीचरणानां मंगलाशासनपूर्वकं लोककल्याणार्थं राजराष्ट्राभिवृद्ध्यर्थं क्षेत्राभिवृद्ध्यर्थं सर्वसंवत्समुद्ध्यर्थं समस्तमङ्गलावाप्त्यर्थं एवं कल्याण महोत्सव कर्मकर्तॄणां यजमानानां सेवितुमागतानां भक्तानां सर्वासां प्रजानां सर्वेषां प्राणिनां च क्षेमस्थैर्य धैर्य वीर्य विजयाभयायुरारोग्यैश्वर्य धनधान्य पुत्रपौत्राभिवृद्ध्यर्थं धर्मार्थकाममोक्षाख्य चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं आध्यात्मिकाधिभौतिकतापत्रय निवारणार्थं భగవద్భాగవతాచార్య స్వామి యొక్క అనుగ్రహంగా అక్షతలను మనకి అందిస్తారు. ఆ తర్వాత పుణ్యాహవాచన కార్యక్రమం అవుతుంది.